इति श्लोकः आसीत् इति मन्ये। आं महोदय। आम्। परिवर्तिनि संसारे मृतः को वा न जायते स जातो येन जातेन याति वंशः समुन्नतिम्। परिवर्तिनि रूपम् सप्तमी विभक्ति एकवचनम्। परिवर्तन् इति शत्रुप्रत्ययः। बहूनां मनसि सामान्यतः एतस्मिन् विषये कश्चन संशयः। संशयः इत्यस्य स्थाने प्रायः किमिति वक्तुं शक्यते। अत्र एतादृशं चिन्तनम् अन्यासु भाषासु न लभ्यते एव सामान्यतः। परिवर्तिनि इत्यत्र परिवर्तन् इति शब्दः वर्त धातोः। परिवर्तन् परिवर्तनं परिवर्तन्तं परिवर्तता परिवर्तते परिवर्ततः परिवर्ततः परिवर्तिनि इति ततः शब्दः। तत् शत्रुप्रत्ययः अस्ति इति कारणेन संसारे इति शब्दः अस्ति सप्तमी विभक्तौ पुनः। अत्र विशेषः नाम एतस्य शब्दस्य प्रयोगः अस्माकं सामान्यतः कन्नडभाषायामपि षष्टिविभक्तावेव भवति सामान्यतः। कथमिति? परिवर्तिनि संसारे इत्यत्र परिवर्तिसुत्तिरुवन्तः संसारदल्लि अन्तः इति तत्र प्रत्ययः कश्चन युज्यते कन्नडभाषायामपि। यदि अन्यभाषिकाः अत्र सन्ति चेत् तेलुगुभाषिकाः स्युः, मलयाळभाषिकाः वा स्युः, तमिळुभाषाजनाः अपि स्युः, ते कृपया वक्तुमर्हन्ति अस्मिन् विषये। परिवर्तिनि संसारे इत्यत्र परिवर्तिनि इति शब्दस्य सप्तमी विभक्त्यन्तरूपं किमपि तादृशं वर्तते वा इति, अथवा तत्रापि तत् सामान्यतः अव्ययत्वेन वा तथा प्रयोज्यते वा इति मम प्रश्नः अस्ति। यः कोऽपि वा अस्य विषयस्य कृते उत्तरं दातुम् अर्हति। प्रश्नः अवगतः इति मन्ये। तद् तेलुगुभाषायामपि तद् परिवर्तनी इति शत्रुप्रत्ययस्य उपयोगं भवति वा इति। परन्तु अर्थः कः भवति? कन्नड तेलुगुभाषायां किमपि वदतु तर्हि परिवर्तिनि संसारे इत्यस्य। परिवर्तिञ्च बडिन संसारं। बडिन किमर्थं? परिवर्तिञ्च बडिन इत्युक्ते भूतकालं भवति। अतः अहं यद्यपि अन्यां भाषां न जानामि, कन्नड हिन्दी आङ्ग्लं विहाय संस्कृतेन साकम्, अहं तु कुत्रापि न दृष्टवान् अस्मि एतादृशं वैशिष्ट्यं। परिवर्तिनि इति तत्र सप्तमी विभक्त्यन्तः। बदलागुत्तिरुवल्ली जगत्तिनल्ली इति तत्र सामान्यतः अर्थः संस्कृतभाषायां चिन्तनीयं चेत्, तथा अस्माकं भाषायां चिन्तनीयं चेत्। परन्तु बदलागुत्तिरुवल्ली जगत्तिनल्ली इत्यस्य स्थाने अस्माकं प्रयोगः किं भवति? बदलागुत्तिरुवन्तः जगत्तिनल्ली इति तावदेव भवति। तत्र बदलागुत्तिरुवन्तः इत्यत्र तद् अव्ययत्वं प्राप्नोति कदाचित्। तत्र संसारः इति शब्दः सप्तमी विभक्ति। परिवर्तिन्यां महिलायां परिवर्त्यां स्थित्यां, तत् कन्नडभाषायां किं भवति? परिवर्तने आगुत्तिरुवन्तः स्थितियल्ली। स्थितिः इति स्त्रीलिङ्गशब्दः। परिवर्तिन्यां महिलायां परिवर्तने आगुत्तिरुवन्तः महिಳೆयल्ली, तथैव तत्र प्रयोगः दृश्यते। अन्यः कोऽपि? अन्यभाषिकः कश्चन? यदि तेलुगु तमिळु जनाः सन्ति चेत् कृपया वदन्तु।
तत् इदानीं तदपि पश्यन्तु कृपया, तस्मिन् विषये अस्माकं चिन्तनं भवेदेव। यतोहि अस्माकं भाषाशुद्धिः भवितव्यमिति सदा अपेक्षा वर्तते एव किल। अतः इदानीं शत्रुप्रत्ययः इति यद् भवति कृदन्तानां सामान्यतः शत्रुप्रत्ययं विशेषतया सः हसन् पाठयति, सः पाठयन् हसति। ಅವನು ಅಥವಾ ಶಿಕ್ಷಕಃ इति ವದಾಮः। ಶಿಕ್ಷಕನು ನಗುತ್ತಾ ಪಾಠ ಮಾಡುತ್ತಾರೆ। ನಗುತ್ತಾ इति शब्दः अव्ययत्वं प्राप्नोति कन्नडभाषायां। ಶಿಕ್ಷಕರು ಅಥವಾ ಮಕ್ಕಳು ಛಾತ್ರಾः ಹಸन्तಃ ಪಾಠಂ ಶೃಣ್ವಂತಿ। ಮಕ್ಕಳು ನಗುತ್ತಾ ಪಾಠವನ್ನು ಕೇಳುತ್ತಾರೆ। ಅತ್ರಾಪಿ ಪುನಃ ಹಸಂತಃ ಇತ್ಯಸ್ಯಾಪಿ ನಗುತ್ತಾ ಇತಿ ತತ್ರ ಅವ್ಯಯತ್ವಂ ಭವತಿ ತತ್ರ ಶಬ್ದಃ। अतः संस्कृतभाषायां यथा अस्माकं दृढता भवेत्, यथा भवति यदा भवति तदा अस्माकं चित्ते भवितव्यं मनसि किमिति एवं एतत् अव्ययत्वं न प्राप्नुयात्, एतत् अव्ययं न। अतः आङ्ग्लभाषायामपि अस्य व्यञ्जनं कष्टम्। शत्रुप्रत्ययस्य सामान्य उल्लेखः एव अत्यन्तं क्लिष्टम् आङ्ग्लभाषायां तु। अतः यदा वयं पाठयामः अन्येभ्यः, यदा अस्माकं ज्ञानं वर्धते तस्मिन्नपि सन्दर्भे एनमपि विषयम् अस्माकं मनसि निधाय वयम् अग्रे गच्छामः, यत्र शत्रुप्रत्ययस्य शानजपि तथैव शानज् प्रत्ययेपि एषा एव समस्या जायते यत् सप्तमी विभक्तिस्तु तत्र प्रसक्तिरेव नास्ति, विभक्तीनां प्रसक्तिरेव न भवति। सर्वत्रापि सर्वदा तद् अव्ययत्वमेव प्राप्नोति। अतः जागरूकाः भूत्वा वयम् एतस्मिन् विषये चिन्तनं कुर्मः। यस्य कस्यापि वा सन्देहः अथवा न ज्ञातः इति अस्ति वा अत्र विचारः? In the changing world अस्ति वा परिवर्तने? In the changing world तत्र सन्दर्भे अवश्यम् अस्ति एव। In the changing world, in the constantly changing world तत्र सन्देहः नास्ति। तत्र इन् इति शब्दः अस्ति किल, तत्र उभयत्रापि तत् तिष्ठति। चेंजिंग तथा वर्ल्ड इति उभयत्रापि तस्यैव प्रसक्तिः। अस्तु, इदानीं तद् वदतु नाम गच्छन्तं बालकं पृच्छ इति वदामि चेत् किं भवति तत्र आङ्ग्लभाषायाम्? Ask the boy who is going out. Ask the boy who is going. अस्तु महोदय। ओके, गच्छता बालकेन पुस्तकम् आनय। गच्छता बालकेन किं भवति अर्थः? Bring the book from the boy. अस्तु महोदय। Bring the book from the boy who is going. अस्तु वा? तत्र bring the book इति आगतं, पुस्तकम् आनय इति आगतम्। अस्तु वा? तत्र फ्रम् इति पञ्चमी विभक्तिः आगता। अस्तु इत्यत्र तत्र तृतीया विभक्तिः न ज्ञायते एव। सत्यं किल? अस्तु महोदय। किमर्थम् एवं प्रश्नकरणम् इत्युक्ते अस्माभिः ज्ञातव्यः विचारः, अस्माकं भारतीयभाषाणां यस्य कस्यापि वा अवगमनं सुलभम्। यतोहि अत्र अस्माकं संस्कृतेः भावः दृश्यते। अत्र भाषायां काम्प्लेक्सिटी अस्ति, तत्र सन्देहः नास्ति। वैचारिक उन्नतिरपि वर्तते एव, तत्रापि सन्देहः नास्ति। परन्तु तत्साकम् अस्माकं मनसि भवेत् यत् एतादृशं काम्प्लेक्सिटी, एतादृशम् उन्नतिं वयं सामान्यजीवनेपि द्रष्टुं शक्नुमः, कुर्मश्च। अतः यदा यदा अस्माकं भाषायां प्रयोगः इत्यादिकं भवति तदा एतान् सर्वानपि निधाय मनसि वदामः वा इत्युक्ते न सर्वदा, परन्तु साक्षात् मुखात् निर्गच्छत्येव किल सम्यक्तया वाक्यानि।
अतः अस्माभिः एतस्य प्रतिदिनमिव किञ्चिदिव अभ्यासं वा करणीयम्। एतस्य सौष्ठवं कथं वर्तते, एतस्य किमिति कथं तत्र संरचना कथं वर्तते, क्तप्रत्ययस्य यदा कर्मणि रूपाय तस्य प्रयोगः तत्र तु महत् कष्टं केभ्यश्चित्। बालकः गतः, द बॉय वेंट, तत्र सन्देहः नास्ति। बालकेन गतः इत्युक्ते बालकेन ग्रामः गतः इति वदामश्चेत् तत्र आङ्ग्लभाषायां तु अत्यन्तं क्लिष्टं, कन्नडभाषायामपि कदाचित् हासाय। बालकರಿಂದ ग्रामो होगल्पट्टितु इत्युक्ते तत्र सर्वेषामपि पुनः क्लेशाय एव। इदानीम् आधुनिककाले अथवा अद्यतनकाले बहूनां छात्राणां कन्नडभाषायाः विरक्तिः कुतः इत्युक्ते कर्मणि प्रयोगस्य कारणेन एव इति कदाचित् श्रुतं मया। तत्र हळेगन्नड भवति, तत् बहु क्लिष्टभाषा वर्तते इति। इत्युक्ते सर्वमपि सुलभमेव भवेत् इति। परन्तु यदि वयम् एवम् एतां भाषां यदि वयं जानीमश्चेत्, भाषा सौलभ्यम् यदि अस्माभिः कल्प्यते चेत् अस्मभ्यमेव तावत्, तर्हि भाषायाः उपयोगः इतोपि सुकरं भवति किल। अतः जीवने यद्यपि अस्माकं मनसि काम्प्लेक्स् केचन भाषायां कृतवन्तः, अन्ये केचन कार्येष्वेव कृतवन्तः सन्ति, उद्योगेषु वा तथा केचन स्वजीवनेषु एव, केचन स्वचिन्तनेन केवलं नाम अत्यन्तम् उन्नतचिन्तनं विचिन्त्य स्वस्मिन्नेव स्थापयन्ति दोषं तु कुर्वन्तः भवन्ति। अग्रे गच्छामश्चेत् परिवर्तनकाले मृतः को वा न जायते। परिवर्तनसंसारे जगत् सर्वदा परिवर्तनमस्ति, अवश्य परिवर्तते एव। जगत् इति शब्दस्य एव तत्र धातुः वर्तते। निरन्तररूपेण यत् चलति तज्जगत्, तस्य जगतः विशेषः। अस्माकं देशे प्रायः अन्यत्र न विद्यते इति कारणेन वदन्नस्मि। अस्माकं देशे संस्कृतभाषायां केचन शब्दाः समानार्थकशब्दयुक्ताः सन्ति। समानार्थकं किं तदैव अर्थं बोधयति। सोत्पिष्टः उदाहरणार्थम् श्वः अस्ति। श्वः इति शब्दस्य अपरं नाम इत्युक्ते आङ्ग्लभाषायां कथयामः, स्टीट् इति कथयामः। तथैव इतोपि द्वित्राः शब्दाः सन्ति। कोल्ट् इति कथयामः कदाचित्, तस्य क्षोः। पुनः अन्येपि द्वित्राः शब्दाः सन्ति तत्र। किमर्थं तथा नाम दत्तम् इति वयं जानीमः, परन्तु सर्वेषां वर्तते एव इत्युक्ते बहुना अस्त्येव। इत्यस्ति जम्बो इत्यस्ति तावदेव। मया तावत् अन्यत् कोऽपि अस्ति वा? एलिफेण्ट् इत्युक्ते जम्बो इति कथयन्ति, JUMBO। परन्तु संस्कृतभाषायां अश्वः इत्यस्य अश्वः इत्यस्ति, प्रयः इत्यस्ति, त्वन्मः इत्यस्ति, वाजी इत्यस्ति। एवं कुतः तेषां नामानि नाम तेषां स्वभावानुसृत्य, तेषां क्यारेक्टर्स् अनुसृत्य। अत्रापि केचन स्युः इति मन्ये। गणेशमहोदयस्य नाम दृष्टं तत्र। अमरकोश इत्यस्ति, तथैव शब्दमणिदर्पणः किमपि तथा वर्तते। तथैव यादवस्य कोशः अस्ति, तथैव किमिति तस्य नाम हलायुधकोशः इत्यस्ति, शब्दकल्पद्रुमः इत्यस्ति। तत्र एकस्य शब्दस्य कृते भिन्नभिन्नप्रयोगाः कृताः सन्ति। मम PhD विषयः गजः। तत्र आदौ अमरकोशे उक्तानां गजानां भिन्नभिन्ननाम्नां तथा तेषां विवरणं कृतं मया। तथैव येति
इति तथैव पुनः प्रत्येकस्य तथा तस्य व्युत्पत्तिः व्युत्पत्तिविशेषः अपि दृश्यते। कुतः एवं एतस्मिन् वदन्नस्मि इत्युक्ते अस्माकं भाषा सौष्ठवं कथमस्ति इति पश्यतु। अतः अत्र कवेः आशयः सम्यक्तया वर्तते एव। परिवर्तितसंसारे यः कोऽपि जातः सः अवश्यं म्रियते, सः पुनः जातः भवति। संस्कृतेः विचारः अपि अत्र उक्तः अस्ति। हिन्दूनाम् अत्यन्तं वैशिष्ट्यं जन्मचिन्तनम्। अस्मिन् जन्मनि अस्मि, पुनः कदाचित् तत्र प्रत्यागच्छामि इति। संसारे मृतः कः वा न पुनः जायते, यः कोऽपि वा अवश्यं जायते एव। सत्यं निश्चितमेव। परन्तु सः जातः अर्थद्वयं, पुत्रः इत्यपि अर्थः अस्ति। जननं यः प्राप्तवान् तस्यापि जातः इत्येव अस्ति। सः जातः, येन जातेन यः जनितवान् अस्ति, सः यदि सार्थक्यं प्राप्नोति चेत् कीदृशं सार्थक्यं, तस्य वंशस्य सन्नतिं येन जातेन समुन्नतिं याति। मया कक्षायाम् उक्तमस्ति इति मन्ये। सम् उत उपसर्गद्वयपूर्वक नमु धातोः प्रत्ययः समुन्नतिः इति शब्दः। पुनः चिन्तयन्ति चेत् संस्कृतस्य वैशिष्ट्यं पुनः चिन्तयन्तु इति। सम् इत्युक्ते सामान्यतः सुष्ठु इत्यर्थः। सम्भाषणं सुभाषितम् इत्यर्थे। सम् इत्युक्ते परिपूर्णम् इत्यस्मिन् अर्थे। अतः सम् इत्युक्ते सामान्यतः युक्तं योग्यम् इत्यस्मिन् अर्थे भवति। उत इत्यस्य उन्नतम्, उत्तिष्ठ नाम अत्र व्यत्यासं जानीमः वयं। तिष्ठ इत्युक्ते निल्लु, उत्तिष्ठ इत्युक्ते यद्दु निल्लु, नेरेळु इत्यस्मिन् अर्थे उत्तिष्ठ। उत क्रमणम्, उत्क्रमणम्। अत्र पश्यन्तु, नतिः इति शब्देन साकम् उत इति शब्दस्य प्रयोगः, इति उपसर्गस्य प्रयोगः। नमस्कारः कथं कुर्मः? कदापि शिरः उपरि स्थित शिरसः स्थानं न कदापि उपरि भवति, तत् सर्वदा अधः एव भवति। अतः उत नम इति द्वयस्यापि प्रयोगेन, इति द्वयोरपि प्रयोगेन समो इत्यत्र पुनः समुन्नतिः इत्युक्ते वर्धनम् इति। इत्युक्ते भागबेकु बीगबारदु इति कन्नडभाषायां किञ्चन गाथा वर्तते किल, तथैव समोन्नतिः श्रेष्ठरूपेण नमस्कारः क्रियते, तस्य समुन्नतिः वर्धनम् इति मन्ये। क्षीरस्य नित्यं वृद्धोपदेशः चत्वारि वर्तन्ते, अयविद्या यत्फलं नित्यमपि वाक्यं सुवाच्यं वर्तते। अतः अत्रापि यस्य वंशस्य समुन्नतिः कृता पुत्रेण केवलं जातः, सापत्रमहोदयस्य विचारः स्पष्टमस्ति। अवश्यं वदति यत् प्राणिनः, पक्षिणः, क्रिमिकीटादयः इति प्राप्नुवन्ति। परन्तु अस्माकं वैशिष्ट्यं किं तत्र? वयमपि तत्र जगति इत्यस्मिन् लक्ष्यम्, इत्यस्मिन् विचारम्, इत्यस्मिन् विचारे तावत् कविः अवश्यं वदति
यस्य वंशः श्रेष्ठतां नीतः अस्ति पुत्रेण सः केवलं सः शंकराचार्याणामपि एवं यतः किमर्थमस्य विचारः नाम वयमपि जन्म प्राप्तवन्तः सुकृतेः कारणेन तस्य सार्थक्यं कथं नयामः इति अत्र कवेः प्रश्नः। अतः मम जीवनं केवलं मदर्थं न, मम जीवनं तावत् ज्ञानस्य प्रसाराय, ज्ञानस्य रक्षणाय, ज्ञानस्य संरक्षणाय, ज्ञानस्य वर्धनाय। अस्माकं भाग्यं तावत् संस्कृतम् अस्माकं जीवने आगतमस्ति। वयमपि संस्कृतार्थं किमपि वा कुर्मः, कथञ्चित् वा कुर्मः, केनापि व्याजेन संस्कृतम् अन्येभ्यः वितरामः। अतः तेन किं भवति, अस्माकं वंशसंस्कृतिं प्राप्नोति वा इत्युक्ते प्राप्नुयात्। अद्य मैसूरुनगरस्थ विदुषः एच्.वि. नागराजराव महोदयस्य किमपि पुस्तकं पठन् आसम्। काव्यशास्त्रशिक्षण विद्वान् डॉ. एच्.वि. नागराजराव इति किञ्चन पुस्तकं मदहस्ते इदानीम् अस्ति, मत्पुरतः, धर्मप्रकाशनस्य। तस्य महोदयस्य जीवनं पठित्वा कदाचित् दुःखं भवति। एवं दुःखं सोढ्वा सः इदानीम् अन्तर्राष्ट्रीय अन्तर्देशीय अन्तर्विश्वविद्यालयेन विद्वत्सु प्रथमं स्थानम् अलङ्कुरुते इति। आगामि वर्षस्य 2021 तस्य इति चिन्तयामि। एकं क्षणं तद् दृष्ट्वा वदिष्यामि। सः सत्यं 16/7/1920 तस्मिन् दिवसे सः सुधर्मापत्रिकायाः कृते लेखनस्य आरम्भं कृतवान् अस्ति। इदानीं 50 वर्षाणि जातानि। तस्य लेखनानि अनुस्यूततया प्रवहन्ति। अतः अस्माभिरपि, वयं तु संस्कृतज्ञाः तत्त्वज्ञाः इत्युक्ते विद्वांसः इति वक्तुम् अहमपि न शक्नोमि, अत्र स्युः केचन, परन्तु अस्माकं चित्ते एवं भवतु। किमिति, मया कश्चन प्रयत्नः करणीयः, किमपि वा करणीयः मया। किमर्थम्? अस्माकं ज्येष्ठानां नाम उन्नतीकर्तुं, पुनः उन्नतीकर्तुमेव। सम्यक् विचारः इति मन्ये। ऋग्वेदस्य त्रिसूक्तम् इति एकं किञ्चन सूक्तमस्ति। तस्मिन् एवमुक्तमस्ति, यावदादित्यस्तमति यावद्भाजते चन्द्रमाः, यावद्वायुस्तवायते तावज्जीवजया अजया, येन केन प्रकारेण मोहिनामनुजीवति, परे येषामुपकारार्थं यज्जीवति तज्जीवति। मन्त्रः अत्यन्तं सरलार्थं बोधयति। यावदादित्यस्तमति, यावदादित्यः तपति, यावद्भाजते चन्द्रमाः, यावत् वायुः प्रवायते तावत् जीवजया जयतु इति बोधयति। येन केन प्रकारेण कोहिनां जीवते, यः कोऽपि पुरुषः येन केन प्रकारेण जीवत्येव। तेषामुपकारार्थं कोऽपि उपकारार्थं जीवति चेत् यजीवति यजीवति केवलं सः जीवति। एवमेव येनैव विचारं स्वापि उक्तवन्तः। किमर्थमस्य उल्लेखः अद्य अपि मनसि कापि अन्यविचारः आगतः वा, अथवा कदाचित् छात्राः कथयन्ति किमर्थं आगो निमिलेन भवति इति। मयि किमपि भूतः किमपि प्रविष्टः अस्ति, परन्तु
कविना उक्तः अस्ति अस्माकं वंशस्य उन्नतिः करणीया। समाजस्य उन्नतिः करणीया, अस्माकं देशस्य उन्नतिः करणीया, तस्य उन्नतिः करणीया। अतः वयं सर्वेपि संस्कृतं यावत् शक्यते, यदा यदा शक्यते, यत्र यत्र शक्यते, यथा यथा शक्यते, तथा तथा तदा तदा तत्र तत्र तेषु स्थानेषु सन्दर्भेषु वयं साधयामः, वयम् अग्रे नयामः इति उक्त्वा श्लोकः अवगतः इति विचिन्त्य अग्रे गच्छामि। श्लोकः अवगतः वा? आम् महोदय। अस्तु, अग्रिमः श्लोकः पठति कृपया सूचयतु। अद्य वसन्तमहोदयस्यापि आगमनमस्ति। वसन्तमहोदयः मत्साकं श्लोकं पठेत् इति मम आशा। वसन्तमहोदय कृपया अन्म्यूट् करोतु, अहं श्लोकं वदामि, कृपया अनुवदतु इति प्रार्थना। वसन्तमहोदय वा सुरेखा भगिनी वा? कुसुमस्तवकस्येव वसन्तमहोदयः म्यूट् मध्ये अस्ति। वसन्ते सुरेखा का हेडरो मार्कुडि। अस्तु, अपरः कोऽपि अस्ति कृपया वदतु। कुसुम कुसुमस्तवकस्येव द्वयीवृत्तिर्मनस्विनः मूर्ध्नि वा सर्वलोकस्य विशीर्येत वनेथवा कुसुमस्तवकस्येव द्वयीवृत्तिर्मनस्विनः मूर्ध्नि वा सर्वलोकस्य विशीर्येत वनेथवा। कोऽपि वा एतस्य श्लोकस्य विवरणं दातुं शक्नोति वा? प्रथमं शब्दं छेदं कृत्वा प्रयत्नं करोतु। भवत्याः ध्वनिः मन्दः अस्ति, कृपया उच्चैः वदतु अथवा इदानीं श्रूयते? इदानीं श्रूयते, सम्यक् श्रूयते। कुसुमस्तवकस्य एव अत्र कुसुमस्तवकस्य इति पुल्लिङ्ग षष्ठी बहुवचनम् एकवचनं प्रायः एव इति अव्ययम् इव अस्ति वा तत्र? इव प्रायः इव एव इव कथं वदतु? अत्र गुणः जातः अकार भवति चेत् वृद्धिः भवेत्। सत्यं। द्वयी वृत्तिः चिन्तयामि। वृत्ति इति स्त्रीलिङ्गशब्दः प्रथमा एकवचनं, द्वयी अपि तथा प्रथमा एकवचनम् इति चिन्तयामि। स्त्रीलिङ्गशब्दः। मनस्विनः मनस्विन् पुल्लिङ्गः स्यात्, षष्ठी एकवचनं। मूर्ति तप्पि एकवचनं, मूर्धा इति प्रायः। वा इत्यव्ययं, सर्वलोकस्य इति पुल्लिङ्ग षष्ठी एकवचनं। विशीर्येत इति चिन्तयामि। तत् धातुः अस्ति, विधिलिङ्ग एकवचनं प्रायः। वासेत इति दृश्यते। वने इति वनं शब्दः नपुंसकलिङ्गः, अथवा पुनः
केनापि वा एतस्य अन्वयं वक्तुं शक्यते वा? अन्यः कश्चन प्रयत्नं कुर्यात् वा? वयं जानीमः अन्वयः इत्युक्ते वयं जानीमः इति कारणेन पुनः वदनं तावदेव। अन्वयः इत्युक्ते सामान्यतः प्रो आर्डर् इति कथयन्ति। यदि एतस्य कस्मिंश्चित् वाक्ये योजनं चेत्, वाक्यरूपेण एतत् लिखामश्चेत् तत्र भवति, अन्ते क्रियापदं भवति, मध्ये कर्मपदं भवति, आदौ कर्तृपदं भवति, मध्ये मध्ये स्थानानुकूल्यं कल्पनीयम् अन्येभ्यः विभक्तिभ्यः, अन्याभ्यः विभक्तिभ्यः, अतः एस्ओवी आर्डर् इति कथयन्ति। सामान्यतः अस्माकम् अभ्यासः अस्ति इति कारणेन पुनः स्मारयन् अस्मि। स्मारयन् नाम नेनपिसुत्तिद्देन तावदेव। किमिति सामान्यतः किं करणीयं, प्रथमं विशेषणशब्दाः योजनीयाः, तदनन्तरं कर्तृपदं, तदनन्तरं पुनः विशेषणीयाः कर्मपदं, पुनः विशेषणशब्दाः योजनीयाः, तदनन्तरं कर्मपदं, तदनन्तरं क्रियापदं, तन्मध्ये यथा सौकर्यं, यथानुकूल्यं, यथा आवश्यकता तथा अन्य विभक्ति मध्ये विद्यमानानां शब्दानां योजनं, यदि वा आवश्यकता कोऽपि अध्याहारः इति अयं क्रमः अस्ति श्लोकानाम् अनुवादे अथवा श्लोकानाम् अवगमने। एवं क्रमेण यस्य कस्यापि वा श्लोकस्य वयं सुलभतया अर्थावगमनं कर्तुं शक्नुमः। उदाहरणार्थं यदि शब्दानां परिपूर्णतया ज्ञानमस्ति चेत्, इदानीं मधुस्थे भगवद्गीता अस्ति। भगवद्गीतायाम् एकः कश्चन श्लोकः मया स्वीकृतः इदानीं द्वितीयाध्यायस्य। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः इति तत्र शब्दः वाक्यमस्ति। प्रथमं क्रियापदं बहिष्करणीयम्, इत्युक्ते स्वीकर्तव्यम्। उत्तिष्ठ, कः उत्तिष्ठ, केन उत्थातव्यः, कस्मै उक्तम् एतत्? कौन्तेय उत्तिष्ठ। कीदृशः कौन्तेयः? कृतनिश्चयः। किमर्थं कृतनिश्चयः? युद्धाय कृतनिश्चयः भूत्वा कौन्तेय त्वम् उत्तिष्ठ। किमर्थम् इत्युक्ते हतो वा प्राप्स्यसि स्वर्गं, हतो वा स्वर्गं प्राप्स्यसि। हतः वा पुनः पुल्लिङ्गः, स्वर्गं द्वितीया विभक्तिः, तत्र कर्मपदं, प्राप्स्यसि पुनः क्रियापदं, तत्र एकं वाक्यम् अभूत्। हतः वा स्वर्गं प्राप्स्यसि, जित्वा वा महीं भोक्ष्यसे, जित्वा महीं भोक्ष्यसे, तत्रापि एकं वाक्यम् अभूत्, लघुवाक्यमेव तत्। तस्मात् एतयोः कारणेन हे कौन्तेय युद्धाय कृतनिश्चयः, अध्याहारः कः? भूत्वा उत्तिष्ठ, तावदेव। तत्र अर्थस्य अवगमनं कष्टमेव नास्ति। यत्र यत्र किमपि कष्टमस्ति चेत् तत्र किञ्चित् व्याख्यानं पश्यामश्चेत् कवेः आशयः कः अस्ति इति तैः चिन्तितमासीत् इति वयं वक्तुं शक्नुमः। पश्यतु, अत्र श्लोकस्यापि तावत् कष्टमस्ति न अर्थावगमनम् इति अहं चिन्तयामि। अत्र इदानीम् उदाहरणार्थं पृच्छन् अस्मि, कस्य कस्य शब्दस्य अर्थं वयं न जानीमः, कोऽपि वदतु। यस्य कस्यापि वा भवतु, तत्र बाधा मास्तु। एतस्य शब्दस्य अर्थावगमनं, एतस्य अर्थं न जानामि इति कस्य कस्य शब्दस्य? विशीर्येत इति। विशीर्येत इति सत्यम्। अस्तु, शीर्यते इति शरीरमिति तत्र विचारः। शीर्यते नाम नश्येत इति, नाशं गच्छति, नाशं गच्छेत्, तथा। अग्रे मूर्ध्नि पृच्छतु महोदय। मूर्ध्नि, मूर्ध्नि इत्युक्ते शिरसि, मस्तके। द्वयि
द्वयि इत्युक्ते द्वौ द्वे द्वे तत्र बका इत्युक्ते तत्र बकः न पक्षि वा? स्तबक इति पूर्णं शब्दः पूर्णः शब्दः स्तबक ओ कुसुमस्तबकस्येव स्तबक इत्युक्ते फ्लवर् पार्ट् ऑफ अ फ्लवर् बोके बोके इति कथयामः बोके। किल पुष्पाणां सङ्ग्रहः अहं प्रयत्नं करोमि किं महोदय? अवश्यं करोतु भगिनि मनस्विनः वृत्तिः द्वयी कुसुमस्तबकस्य इव द्वयी वर्तते इति तत्र मया एड् कृतम्। अव्यवहारः कृतः सत्यम् एकः तु सर्वलोकस्य मूर्ध्नि वा भवेत् अथवा वने विशीर्येत इति। सत्यं तावदेव अत्यन्तं सुलभमस्ति ज्येष्ठानां श्रेष्ठानाम् अतः मनस्विनः कुसुमस्तबकस्य इव द्वयी वृत्तिः तावदेव एकं वाक्यं सम्पन्नम् तत्र वर्तते भवति शक्यते तत्र दोषः नास्ति मनस्विनः तत्र पुनः चिन्तनं कुर्मः मनस्वी इति शब्दस्य अर्थः कः इति यदि वयम् अन्विषामश्चेत् अग्रे ज्ञायते मनः अस्य अस्ति इति मनस्वी अरे ममापि मनः अस्ति इति कोऽपि वक्तुं शक्नुयात् परन्तु मनः इत्यस्य वयं तत् स्टाण्डर्ड् वदामः किल मानविषये तद् वदामः किल परिपूर्णता यदि अस्ति चेदेव मनस्वी इति इदानीं यस्य कस्यापि न भवति इत्युकारणेन न कस्यापि मनः अस्ति इति वक्तुं शक्नुमः वा इत्युक्ते तथा नास्ति इदानीम् एतस्मिन् सन्दर्भे वयं भारतीयशिक्षणस्य तथा वैदेशिकशिक्षणस्य अन्तरं ज्ञातुं शक्नुमः अस्माकं कथं पासिटिव् अस्ति इति पश्यतु मनः अस्य अस्ति इति मनस्वी मनः इत्यस्य पुनः इच्छा इत्यपि भवितुमर्हति एतस्य इच्छा अस्ति किं कर्तुम् एतद् अवगन्तुम् एवं ज्ञातुम् तथैव मनस्विनः किं कुर्वन्ति इति तेषां मनः अस्ति चेत् यत्किमपि वा कर्तुं शक्नुवन्ति कथञ्चिद्वा ते कुर्वन्ति एव अतः कश्चन अयमेव भर्तृहरिः एव अग्रे वदति मनसि वचसि काये पुण्यपीयूषपूर्णाः पीयूषः नाम पीयूषं नाम किम् अमृतम् इदानीं पूर्णं चिन्तयन्तु मनसि काये पुण्यपीयूषपूर्णाः इत्युक्ते अर्थः किम् अभूत् तेषां मनसि तेषां वाचि तथा तेषां काये किमस्ति पूर्णतया अमृतमेव अस्ति मनसि वचसि काये पुण्यपीयूषपूर्णाः त्रिभुवनम् उपकारश्रेणिभिः प्रीणयन्तः अग्रिमं वाक्यं पश्यतु एतत् द्वितीयं वाक्यं मास्तु तृतीयं परगुण परम अणून् पर्वतीकृत्य कविः कथं वदति पश्यतु परगुण परम अणून् परमाणून् नाम परगुण नाम अन्यस्य सद्गुणः यावत्वा अणुवत् भवति चिन्ता नास्ति परन्तु ते किं कुर्वन्ति पर्वतीकृत्य पर्वतवत् तद्गुणं ते संश्लाघ्य श्लाघयित्वा किं कुर्वन्ति नित्यं सर्वदा निजहृदि शुद्धहृदये तावत् विकसन्ति ते पुष्पवत् अरळुत्तारे विकसन्ति एतादृशाः सन्तः कियन्तः सन्ति इति यदा सः प्रश्नं करोति सत्यं छ कालः अपगतः न कोऽपि एवं चिन्तयति अहं चिन्तयामि मम मित्रं सः कीदृशः दुष्टः इति चिन्तयामि चेत् मम गतिः का अभूत् अहमपि भवितुमर्हेम किल
अर्हामि किल तावत् वयमपि तद् भवितुम् अर्हेम किल अतः अस्माकं भारते अस्माकं देशे अस्माकं चिन्तनं सर्वमपि सकारात्मकम् आसीत् अत्रापि पश्यतु सः सर्वलोकस्य मूर्ध्नि वा तिष्ठति इत्युक्ते सर्वैरपि मान्यः सर्वैरपि पूज्यः वा भवति तत्र सन्देहः नास्ति अथवा यत्र सः आरोहितः यत्र तस्य विकसनम् अभवत् सः तत्रैव नाशं गच्छति अन्यस्य कृते अन्यस्य पुरतः गत्वा भिक्षां न याचते मनस्विनः यदि कर्तुं शक्नुवन्ति ते परिपूर्णतां यान्ति यदि कर्तुं न शक्नुवन्ति चेत् ते यत्र सन्ति ते तत्रैव सुखेन उपविशन्ति अन्यस्यापि चिन्तनं न कुर्वन्ति ते अभ्यासः कस्य एवं कुसुमस्तबकस्य बोके इत्यस्य स्थाने हूविन गोञ्चलु इति कथयामः किल तदेव किल एवं क्रमेण सज्जनानां गुणः अत्र वर्णितः अस्ति भर्तृहरिणा इत्युक्ते अहं कीदृशः अस्मि इति अत्र कदाचित् प्रश्नकरणेन एतस्य अग्रिमः मार्गः दृश्यते इदानीं तु कोविड् अनन्तरं तु सर्वत्रापि याचनमेव कस्य कृते याचनं मम कृते याचनं मम जात्यर्थं याचनं मम वेतनार्थं याचनं ह्यः तु परह्यःस्तु विधानपरिषदि स्थानार्थं याचनं तत्र भिक्षाकरणं मम कृते मत्कृते मम तद् उन्नतिः न तत् परन्तु मनस्विनः किं कुर्वन्ति यदि कर्तुं शक्नुवन्ति चेत् ते जगतः मूर्ध्नि वा तिष्ठन्ति यदि कर्तुं न शक्नुवन्ति चेत् तेषां नाशः वा भवतु ते चिन्तामपि न कुर्वन्ति तत् तेषां नासीदिति कारणेन अतः मनस्विनः वयमपि भवेम तावत् सर्वलोकस्य मूर्ध्नि अस्मिन्नेव जन्मनि भवितव्यम् इति नास्ति यद्यपि परन्तु अभ्यासः कृष्णः वदति किल अभ्यासात् सिद्धिमाप्नोति इति नैरन्तर्येण अभ्यासं कुर्मश्चेत् अस्मिन् जन्मनि नो चेत् अग्रिमजन्मनि वा अस्माकं तु सर्वेषामपि मूर्ध्नि भवत्येव जीवनं वयं न जानीमः भारतीयाः स्मः किल अस्माकं विश्वासः एव अपनीतः अस्ति अस्माकं शिक्षणं तावत् सकारात्मकं नास्ति यद् नास्ति अस्मासु तदेव अधिकं ब्रवीति परन्तु विश्वासः भवतु यदि वयं सुष्ठु रीत्या हिन्दू जीवनं कुर्वन्तः स्मः चेत् वयम् अवश्यं जगतः मूर्ध्नि एव स्मः धर्ममार्गे गच्छामश्चेत् धर्म एव अत्यधिकं वर्तते अस्माकं जगति अतः वयं धर्ममार्गे स्मः चेत् एतादृश विचारं यद् वदति तस्य किं नयनं कुर्मश्चेत् तेन साकं यदि अस्माकमपि जीवनं गच्छति चेत् तदा अस्माकं श्रेष्ठता भवत्येव इति चिन्तयामः अग्रिमं श्लोकं पठित्वा विरमामः इति वदामि सन्त्येऽपि बृहस्पति प्रभृतयः मया उच्यते सन्त्यन्येऽपि बृहस्पति प्रभृतयः सन्त्यन्येऽपि बृहस्पति प्रभृतयः सन्त्यन्येऽपि बृहस्पति प्रभृतयः सम्भाविताः पंचशाः सम्भाविताः पंचशाः सम्भाविताः पंचशाः सम्भाविताः पंचशाः तान् प्रत्येष विशेष विक्रम रुचि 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 राहुर्न वैरायते राहुर्न वैरायते राहुर्न वैरायते राहुर्न वैरायते वावेव ग्रसते
द्वावेव ग्रसते द्वावेव ग्रसते द्वावेव ग्रसते दिवाकरनिशा प्राणेश्वरौ भास्वरौ दिवाकरनिशा प्राणेश्वरौ भास्वरौ दिवाकरनिशा प्राणेश्वरौ भास्वरौ दिवाकरनिशा प्राणेश्वरौ भास्वरौ प्रातः पर्वणि पश्य दानवपतिः भ्रातः पर्वणि पश्य दानवपतिः भ्रातः पर्वणि पश्य दानवपतिः भ्रातः पर्वणि पश्य दानवपतिः शीर्षावशेषाकृतिः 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 शीर्षावशेषाकृतिः। अन्तिमः प्रश्नः मम अद्यतनकक्ष्यायाः। भ्रातः इति शब्दस्य रूपं किम्, अर्थः कः? भ्रातुः ब्रदर। रूपं किम्? एकवचनं, प्रथमा विभक्ति एकवचनम्। अन्यस्य कोऽपि अन्यदुत्तरम्? महोदय ऋकारान्त अहं वदामि वा? वदतु वदतु, यः कोऽपि वा वक्तुं शक्नोति, वदतु। ऋकारान्त पुल्लिङ्ग भ्रातृशब्दस्य सम्बोधना प्रथमा विभक्तिः एकवचनम्। तर्हि तस्य वचनं किं भवति? तत् कथं वदति आङ्ग्लभाषायाम्? ओ ब्रदर। आधुनिककाले सामान्यतः अस्मिन् वर्षे नास्ति श्रवणं, परन्तु प्रतिवर्षमपि वयं शृणुमः एव। जनाः अथवा छात्राः सामान्यतः अन्यं प्रति ब्रदर्, तद् अङ्गल ब्रदर् इति कथयन्ति एव। अत्र तस्मिन् 7मे शतके एव एतस्य कस्य भर्तृहरेः अपि भ्रातः इति तत्र वचनमासीत्, ब्रदर्। तथा नास्ति इति वक्तुं तस्यापि वचनं किमपि अस्ति। पर्वणि पश्य इति तस्य वर्तते। ब्रो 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 सत्यम्। अतः किमर्थं वदनस्मि इत्युक्ते इदानीं यद्यद् वर्तते तत्सर्वमपि आधुनिकमिति नास्ति। अस्माकमेव तत्सर्वमपि भ्रातः इति पूर्णतया वक्तव्यमासीत्। तैः ब्रो सिस् इति कथयेयुः। पश्यामः अग्रे किं भवति इति। अस्तु, शान्तिमन्त्रम् उक्त्वा यदि यस्य कस्यापि सन्देहः नास्ति चेत् कृपया शान्तिमन्त्रम् उक्त्वा विरमामः। धन्यवादः। शुभम्।